आरम्भं कुर्मः। आदौ प्रार्थनां कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। सर्वेषां हार्दं स्वागतम्। अद्य वयं पठितान् शब्दान् किञ्चित् पुनरावर्तनं कुर्मः। तथैव याचति याच धातोः आत्मनेपदिरूपाणि तथा कावेरी इति पाठस्य अभ्यासं च कुर्मः। पुनश्च पुस्तकं पुनः लेखनीं च समीपे स्थापयन्तु। अद्य उक्तलेखनं भविष्यति। रजनी भगिनी। नमस्ते भगिनी। नमस्ते। ईकारान्तः स्त्रीलिंगः मति शब्दः मतिः मति मतयः हेमते हेमति हेमतयः मतिं मति मतिः मत्या मतिभ्यां मतिभिः मत्यै मतये मतिभ्यां मतिभ्यः मत्याः मतेः मतिभ्यां मतिभ्यः मत्याः मतेः मत्योः मतीनां मत्यां मतौ मत्योः मतिषु। सम्यक् भगिनी, धन्यवादः। धन्यवादः। प्रकाश मोहिनी भगिनी। नमो नमः। नमो नमः। इकारान्तः स्त्रीलिंगः मति शब्दः मतिः मति मतयः हेमते हेमति हेमतयः मतिं मति मतिः मत्या मतिभ्यां मतिभिः मत्यै मत्ये मतिभ्यां मतिभ्यः मत्याः मतेः मतिभ्यां मतिभ्यः मत्याः मतेः मत्योः मतीनां मत्यां मतौ मत्योः मतीषु। मतीषु ह्रस्वः। मतीषु। पुनः चतुर्थी विभक्तिम् एकवारं पठतु भगिनि। मत्यै मत्ये मतिभ्यां मतिभ्यः। तत्र मत्यै मतये तकारः पूर्णः उच्चारणीयः। मत्यै मतये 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 मतये। सम्यक्, धन्यवादः भगिनी। धन्यवादः। चंद्ररेखा भगिनी। इकारान्तः स्त्रीलिंगः लक्ष्मी शब्दः लक्ष्मीः लक्ष्म्यौ लक्ष्म्यः हे लक्ष्मी हे लक्ष्म्यौ हे लक्ष्म्यः लक्ष्मीं लक्ष्म्यौ लक्ष्मीः लक्ष्म्या लक्ष्मीभ्यां लक्ष्मीभिः लक्ष्म्यै लक्ष्मीभ्यां लक्ष्मीभ्यः लक्ष्म्याः लक्ष्मीभ्यां लक्ष्मीभ्यः लक्ष्म्याः लक्ष्म्योः लक्ष्मीणां लक्ष्म्यां लक्ष्म्योः लक्ष्मीषु। सम्यक् भगिनी, धन्यवादः। अदिति महोदय। राम राम राम। राम राम राम। इकारान्तः स्त्रीलिंगः लक्ष्मी शब्दः लक्ष्मीः लक्ष्म्यौ लक्ष्म्यः हे लक्ष्मी हे लक्ष्म्यौ हे लक्ष्म्यः लक्ष्मीं लक्ष्म्यौ लक्ष्मीः लक्ष्म्या
लक्ष्म्यां लक्ष्मीभ्यां लक्ष्मीभिः लक्ष्म्यै लक्ष्मीभ्यां लक्ष्मीभ्यः लक्ष्म्याः लक्ष्मीभ्यां लक्ष्मीभ्यः लक्ष्म्याः लक्ष्म्योः लक्ष्मीणां लक्ष्म्यां लक्ष्म्योः लक्ष्मीषु। अत्र यत्र दीर्घः अस्ति उदाहरणार्थं लक्ष्मीः लक्ष्मी लक्ष्मीं लक्ष्मी अत्रापि द्विवचने लक्ष्मीभ्यां लक्ष्मीभ्यां लक्ष्मीभिः लक्ष्मीभ्यः ईकारः सम्यक् उच्चारणीयः दीर्घः इति कारणतः। धन्यवादः। धन्यवादः। पूर्वं वयं शम्भुशब्दं पठितवन्तः। अद्य शम्भुशब्दवत् समानं भवति गुरुशब्दस्य रूपाणि, तद् अद्य पठामः। सीतारामन् महोदय। राम राम राम। राम राम राम। उकारान्तः पुल्लिङ्गः गुरुशब्दः गुरुः गुरु गुरवः हे गुरो हे गुरु हे गुरवः गुरुं गुरु गुरून् गुरुणा गुरुभ्यां गुरुभिः गुरवे गुरुभ्यां गुरुभ्यः गुरोः गुरुभ्यां गुरुभ्यः गुरोः गुर्वोः गुरूणां गुरौ गुर्वोः गुरुषु। सम्यक् महोदय, धन्यवादः। धन्यवादः महोदय। नटराज महोदय। राम राम। राम राम। गुरुः गुरु गुरवः हे गुरो हे गुरु हे गुरवः गुरुं गुरु गुरून् गुरुणा गुरुभ्यां गुरुभिः गुरवे गुरुभ्यां गुरुभ्यः गुरोः गुरुभ्यां गुरुभ्यः गुरोः गुर्वोः गुरूणां गुरौ गुर्वौ गुरुषु। गुरौ गुर्वोः। आम्, गुरुषु। सम्यक्, धन्यवादः। धन्यवादः। अन्नपूर्णा भगिनी। राम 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 भगिनी। राम राम राम। उकारान्तः स्त्रीलिङ्गः धेनुशब्दः धेनुः धेनु धेनवः हे धेनो हे धेनु हे धेनवः धेनुं धेनु धेनुः धेन्वा धेनुभ्यां धेनुभिः धेन्वै धेनवे धेनुभ्यां धेनुभ्यः धेन्वाः धेनोः धेनुभ्यां धेनुभ्यः धेन्वाः धेनोः धेन्वोः धेनूनां धेन्वां धेनौ धेन्वोः धेनुषु। सम्यक् पठितं भगिनी, धन्यवादः। धन्यवादः। एवं यत्र महाप्राणः भवति तत्र किञ्चित् शक्तिः अधिका स्थापनीया भवति। बृन्दा भगिनी। आं भगिनि। उकारान्तः स्त्रीलिङ्गः धेनुशब्दः धेनुः धेनु धेनवः हे धेनो हे धेनु हे धेनवः धेनुं धेनु धेनुः धेन्वा धेनुभ्यां धेनुभिः धेन्वै धेनवे धेनुभ्यां धेनुभ्यः धेन्वाः धेनोः धेनुभ्यां धेनुभ्यः धेन्वाः धेनोः धेन्वोः धेनूनां धेन्वां धेनौ धेन्वोः धेनुषु। धन्यवादः भगिनी। धन्यवादः। पाठयामि एतत्।
सत्यजित् महोदय। अनुवदतु। नमो नमः। तुयाश्रयान् चायां तुयांचु याञ्चायां यांचयाम वर्तमानकाले वर्तमानकाले लट्लकार आत्मनेपदरूपाणि लट लकार आत्मनेपदरूपाणि याचते याचेते याचन्ते जाचते जाचेते जाचन्ते याचसे याचेथे याचध्वे जाचसे जाचेथे जाचध्वे याचे याचावहे याचामहे जाचे जाचावहे जाचामहे। धन्यवादः महोदय। नमो नमः। पद्मानारायण भगिनी। राम राम राम। राम राम राम। तुयाश्रयाञ्चायां तुयांचयाच्यायां वर्तमानकाले वर्तमानकाले लट्लकार आत्मनेपदरूपाणि लट्लकार आत्मनेपदरूपाणि याचते याचेते याचन्ते याचते याचेते याचन्ते याचसे याचेथे याचध्वे याचसे याचेथे याचध्वे याचे याचावहे याचामहे याचे याचामहे याचामहे। पुनः यांच याचे याचते ओके अन्तिमम् उत्तमपुरुष याचे याचावहे याचामहे। धन्यवादः भगिनी। धन्यवादः। अरुण महोदय। नमस्ते महोदय। नमस्ते। तुयाश्रयाञ्चायां तुयाश्रयाञ्चायां भूतकाले भूतकाले लङ्लकार आत्मनेपदरूपाणि लङ्लकार आत्मनेपदरूपाणि अयाचत अयाचेताम् अयाचन्त अयाचत अयाचेताम् अयाचन्त अयाचथाः अयाचेथाम् अयाचध्वम् अयाचथः अयाचेथाम् अयाचध्वम् अयाचे अयाचावहि अयाचामहि अयाचे अयाचावहि अयाचामहि। सम्यक् महोदय। धन्यवादः। धन्यवादः महोदय। दीना भगिनी। राम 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 भगिनी। राम राम राम। तुयाश्रयाञ्चायां तुयांश्रुयांचायां भूतकाले भूतकाले लङ्लकार आत्मनेपदरूपाणि लङ्लकार आत्मनेपदरूपाणि अयाचत अयाचेताम् अयाचन्त अयाचत अयाचेताम् अयाचन्त अयाचथाः अयाचेथाम् अयाचध्वम् अयाचथाः अयाचेथाम् अयाचध्वम् अयाचे अयाचावहि अयाचामहि अयाचे अयाचावहि अयाचामहि। धन्यवादः। धन्यवाद। नरसिंहन् महोदय। नमो नमः। नमो महोदय। नमः। तुयाश्रयाञ्चायां तुयाश्रयाञ्चायां आज्ञार्थे प्रार्थनार्थे आख्यार्थे प्रार्थनार्थे लोट्लकार आत्मनेपदरूपाणि लोट्लकार आत्मनेपदरूपाणि
याचतां याचेतां याचन्तां याचतां याचेतां याचन्तां याचस्व याचेथां याचध्वं याचस्व याचेतां याचध्वं याचैयाचावहै याचामहै याचै याचावहै याचामहै। धन्यवादः महोदय। धन्यवादः महोदय। कृष्णप्रसाद महोदय। त्रियाञ्चायाम् आज्ञार्थे प्रार्थनार्थे लोट्लकार आत्मने पदरूपाणि लोट्लकार आत्मनेपदरूपाणि याचतां याचेतां याचन्तां याचतां याचेतां याचन्तां याचस्व याचेथां याचध्वं याचस्व याचेथां याचध्वं याचैयाचावहै याचामहै याचै याचावहै याचामहै। धन्यवादः महोदय। धन्यवादः। एवम् अत्र आत्मनेपदरूपाणि भवन्ति। गतपर्याये परस्मैपदरूपाणि कथं भवन्ति इति पठितानि। अत्र याञ्चायाम् इत्यत्र टङ्कणदोषः अस्ति, तत् परिवर्त्य स्थापयामि। अग्रे पश्यामः। इदानीम् एकादशपाठस्य कावेरी इति पाठस्य अभ्यासं कुर्मः। तत्र पूर्वं मया उक्तमासीत् कावेर्याः पुराणकथां लिखित्वा आगच्छन्तु इति। तत्र यः कोऽपि लिखितवान् चेत् अनन्तरं यदा तस्य पर्यायः भवति तदा 5 जनान् पृच्छामि, यतोहि अधिकान् पृच्छामि चेत् समयः गच्छति। वेङ्कट जयरामन् महोदय। कर्नाटकस्य जीवनदी कावेरी। आम्। कावेर्याः उद्भवस्थानं कुत्र? कावेर्याः उद्भवस्थानं तलकावेरी। दक्षिणगंगा इति का प्रसिद्धा? दक्षिणगंगा इति कावेरी प्रसिद्धा। कर्नाटके कावेरी नद्याः जलबन्धः कुत्र अस्ति? कर्नाटके कावेरी नद्याः जलबन्धः शिवसमुद्रः भगिनी न जानामि। अस्तु, उत्तरं पश्यामः महोदय। धन्यवादः। धन्यवादः भगिनी। उत्तराणि पश्यन्तु एकवारम्। कावेरी जलबन्धः मैसूर नगरे अस्ति। अत्र द्वितीयम् उत्तरं केवलं तलकावेरी इत्यपि लेखितुं शक्नुवन्ति, सम्पूर्णमपि लेखितुं शक्नुवन्ति। कोडगु मण्डलस्य पश्चिमघट्टप्रदेशस्य तलकावेरी कावेर्याः उद्भवस्थानम् एवमपि शक्यते लेखितुम्। अग्रे
ज्योतिलक्ष्मी भगिनी। नमस्ते भगिनी। नमस्ते। कावेरी कस्य पुत्री? कावेरी कवेरमुनेः पुत्री। कावेर्याः उपनद्यः काः सन्ति? कावेर्याः उपनद्यः शिंशा, हेमावती, अर्कावती, कपिला, कबिनी, लक्ष्मणतीर्थं, लोकपावनी च सन्ति। के कावेरीं स्वकुलदेवता इति भावयन्ति? कोडगुजनाः कावेरी स्वकुलदेवता इति भावयन्ति। लोपमुद्रा कस्य पुत्री? लोपमुद्रा अगस्त्यमुनेः पुत्री। लोपमुद्रा कस्य पुत्री? लोपमुद्रा ब्रह्मणपुत्री। ब्रह्मणः लोपामुद्रा इति। लोपामुद्रा ब्रह्मणः पुत्री। पुनः सः कवेरमुनिः तपः कृत्वा तां पुत्रीत्वेन प्राप्नोति खलु। कदाचित् यः भवतां करेक्शन् इत्यादि करोति तस्य उपरि कः किं साधु उत्तरम् इति कदाचित् निर्णीतं भवति। अतः उभयमपि लिखन्ति चेत् वरम् इति भासते। अस्तु भगिनि, धन्यवादः। धन्यवादः भगिनी। उत्तराणि पश्यन्तु। पाठस्य अन्ते कवेरमुनेः पुत्री कावेरी इति प्रसिद्धा इत्यपि तत्र लिखितमस्ति। अतः तस्मात् कारणात् एव ब्रह्मणः पुत्री पुनः कवेरमुनेः पुत्री इत्यपि शक्यते। यदि उत्तरद्वयमपि लिखन्ति चेत् बहु समीचीनम्। अङ्काः सम्पूर्णतया लभ्यन्ते। अग्रे गच्छामः। अशोक महोदय। समानार्थक पदानि लिखत्। नदी येनी अर्ण, सागरः परु पेरु, सुता पुत्री कन्यका, मुनिः ऋषिः साधु, भूमिः पृथ्वीः मृत्तिका। अस्तु, उत्तराणि पश्यामः। अत्र मुनेः इति ऋषेः पुनः मुनेः च तत्र व्यत्यासः अस्ति। मुनिः वाचं यमः, तस्य सः बहु न भाषते, अल्पभाषी अस्ति। पुनः यत्र सम्भाषणं करणीयं तत्रैव करोति मुनिः। द्वयोः ऋषेः मुनेः च कश्चन लघु व्यत्यासः अस्ति। वसुधा इत्यपि भूमेः समानार्थकमेव। धरा धरित्री, भूः इत्यपि अस्ति। आम्, अत्र प्रथमं पुनः द्वितीयम् अवलोकयन्तु। नदी इत्यस्य सरित् इति समानार्थकम् अस्ति। तर्हि सरितः सर्वे नद्यः कुत्र गच्छन्ति? अन्ते सागरं प्रविशन्ति। सागरे किं लीनाः भवन्ति नद्यः।
अतः समुद्रस्य सरित्पतिः इत्यपि नाम अस्ति। इत्युक्ते सर्वेषां नदीनां किं सर्वाः नद्यः तत्रैव लीनाः भवन्ति इति कारणतः सागरः सरित्पतिः भवति। अग्रे गच्छामः। आम्, के लिखित्वा आगतवन्तः हस्तम् उत्तोलयन्तु। उदधिः इत्यपि सागरस्य पर्यायम्। उषा भगिनी। महोदय, अहं बाकी सर्वं लिखितवती, कथां न लिखितवती। अस्तु, कथां ये लिखितवन्तः ते एव हस्तम् उत्तोलयन्तु। अग्रे वैष्णवी भगिनी लिखितवती वा? आं महोदय। आं, पठतु। कर्णाटकदेशस्य जीवनदी कावेरी नद्याः विषये अनेकाः पुराणकथाः सन्ति। तासु अन्यतमा कथा एवमस्ति। एकदा सर्वाः साधुजनाः हिमालयपर्वते समागताः सन्ति। तत्समयं गरिष्ठा धरणिः हिमालयं प्रति आवर्जिता। एतद् दृष्ट्वा भगवान् शिवः समानं कर्तुम् अगस्त्यमुनिम् आह्वय भवान् दक्षिणप्रदेशं प्रति गच्छतु इति अवदत्। ईश्वरस्य आज्ञा परिगृहीत्वा अगस्त्यमुनिः तस्य कमण्डले गङ्गायाः जलं नीत्वा दक्षिणप्रदेशे पश्चिमघट्टप्रदेशं गच्छति स्म। तत्समयम् एकः काकः तस्य कमण्डलस्य जलं पतित। तज्जलमिव कावेरी नदीम् इति पुराणकथां वदन्ति। अस्तु, कदाचित् एषापि कथा श्रूयते, परन्तु यदि भवन्तः पुस्तके एव दत्तां कथां लिखन्ति चेत् इतोपि समीचीनं। तत्र क्वचित् क्रियापदेषु आह्वयत् इति भवेत् भगिनि। पुनश्च ईश्वरस्य आज्ञां परिगृह्य। अस्तु महोदय। आम्, आज्ञाम् इति द्विवचनम्। उत्तमः प्रयत्नः। अस्तु महोदय, धन्यवादः। धन्यवादः। अशोक महोदय। कवेर मुनिः ब्रह्माणम् उद्दिश्य तपः आचरत्। वररूपेण सन्ततिं प्रार्थयत्। तदा ब्रह्मणः पुत्री लोपमुद्रां पुत्रीत्वेन अलभत् च। एकदा अगस्त्यमुनिः तपः तप्तुम् आगच्छत्। तत्र लोपमुद्राम् अपश्यत। अगस्त्यमुनिः कवेरमुनिम् अवदत्, लोपमुद्रां वृणोति इति। लोपमुद्रा एकां जाता अवदत्, यदि भवान् अन्यत्र गच्छति तर्हि लोपमुद्रा स्वतन्त्रा भूत्वा इतः गच्छति इति। अगस्त्यमुनये एतं विषयम् अङ्गीकृतवान् अभवत्। तदा अगस्त्य लोपमुद्रे विवाहं सम्पन्नः। एतावदेव महोदय। आम्, सम्यक् लिखितं। तत्र क्वचित् विभक्तेः किञ्चित् अवधानं दातव्यम्। उदाहरणार्थम् अगस्त्य मुनये इति कुत्रचित् प्रयोगः कृतः अन्ते। ओके। तत्र अगस्त्य मुनिः अङ्गीकृतवान्। ओके ओके। पुनः अगस्त्यमुनेः लोपमुद्रयोः विवाहः सम्पन्नः। मुद्रे इति न, मुद्रयोः।
धन्यवादः। धन्यवादः भगिनी। किमर्थमहं भवन्तः लिखित्वा आगच्छन्तु इति उक्तवती इति चेत् भवन्तः अपि किं वाक्यरचनां यदा कुर्वन्ति तदा कथं वाक्यप्रयोगः करणीयः इति ज्ञास्यन्ति इति कारणतः एव। अस्तु, चन्द्ररेखा भगिनी। हाँ भगिनी, कावेरी ब्राह्मणः पुत्री आसीत्। सा लोकोद्धारार्थं भूलोके लोपामुद्रा इति नाम्ना न्यवसत्। कवेर मुने अधुना श्रूयते। I didn't hear. कवेर मुनेः तपस्य प्रसन्न भूत्वा ब्रह्मणः कावेरी पुत्री रूपेण कवेर मुनिं प्रदत्तवान्। अतः सा कावेरी इति नाम्ना प्रसिद्धा अभवत्। अगस्त्य मुनिः कावेरी वरयितुं तत्र आगतवान्, परन्तु कावेरी मुनिम् अवदत्, विवाहानन्तरं यदि मुनिः बहुकालं न आगमिष्यति तर्हि सा स्वतन्त्रा भूत्वा ततः गमिष्यति। मुनिः तस्याः एतत् कथनम् अङ्गीकृतवान्। तदा तयोः विवाहः सम्पन्नः भूतः। कोडगु जनाः कावेरीं स्वकुलदेवता इति भावयन्ति। सा दक्षिणगङ्गा इति नाम्ना प्रसिद्धा अस्ति। अस्तु, सम्यक् लिखितं भगिनी। धन्यवादः। धन्यवादः। I wrote more, but I'm not adding. I'm not adding. I deleted other things. I have written more also. अस्तु, यावद् अपेक्षते तावदेव तत्र लिखन्तु, अन्यथा किं भवति, कथा इव भवति परीक्षायाम्। अस्तु, उत्तरम् अहमपि अत्र दर्शयामि। उषा भगिनी पठति वा? पुरा कवेरः नाम संस्कृतभाषया कन्नडभाषया वा कावेरी नद्याः पुराणकथां लिखत। पुरा कवेरः नाम कश्चन मुनिः आसीत्। सः ब्रह्माणमुद्दिश्य तपः अकरोत्। वररूपेण तस्य पुत्रीं लोपामुद्रां पुत्रीत्वेन अलभत। कदाचित् तपः कर्तुम् आगतः अगस्त्यः अहं त्वां वृणोमि इति अवदत् लोपामुद्रां। यदि भवान् अन्यत्र गच्छति तर्हि भवतः निरीक्षायां बहुकालं यापयितुं न शक्नोमि अहम्। धन्यवादः भगिनी। अग्रे अपि अस्ति, अन्यस्य अवकाशं ददामि। आम्। धात्री भगिनी। नमस्ते भगिनी, अहं धृति अस्मि। अस्तु, अस्तु, क्षम्यताम्। तदानीम् अहं स्वतन्त्रा भूत्वा इतः गच्छामि इत्यवदत् लोपामुद्रा। अगस्त्यस्य अङ्गीकारात् तयोः विवाहः सम्पन्नः। कदाचित् अध्यापने लीनः समयं व्यस्मरत् अगस्त्यः। तदा लोपामुद्रा तलकावेरीं गत्वा अन्तर्जले अपतत्। ततः जलरूपेण प्रावहत्। कवेरमुनेः पुत्री कावेरी इत्येव प्रसिद्धा अभवत्। सम्यक्, धन्यवादः। धन्यवादः। एवं लेखितुमपि शक्नुवन्ति। कदाचित् पुस्तकस्थवाक्यानि एव सम्पूर्णं स्थापनीयम् इति नास्ति। इदानीम् अस्माकम् इतोपि स्तरः किञ्चित् प्राथमिकस्तरः अस्ति इति कारणतः पुस्तकस्थवाक्यानि स्वीकृत्य भवतामपि स्थापयितुम् अर्हन्ति। अस्तु, अग्रे। मनस्वी भगिनी, क्षम्यतां, मनस्वी भगिनी। नमो नमः भगिनी, वदतु। भगिनी, पाठ यत्र विद्यमानं पठतु भगिनी। वाक्ये योजयत।
आं भगिनि वाक्ये योजयत कदाचित् बालः कदाचित् भोक्तुं मातरं बाधते यदि तर्हि यदि अनारोग्यमस्ति तर्हि औषधं स्वीकुरु आगत्य बालकः विद्यालयात् आगत्य पाणिपादं प्रक्षालयति प्रवहति गंगा नदी भारतस्य विविध प्रदेशेषु प्रवहति धन्यवादः भगिनी धन्यवादः अत्र पाणिपादम् इत्यस्य अर्थः हस्तं पुनः पादम् इत्येव अर्थः अग्रे एकं वाक्यमासीत् अहमेव पठामि नद्यः सर्वाः नद्यः प्रवह्य सागरं गच्छन्ति ये एतावता अवकाशं न प्राप्तवन्तः हस्तमुन्नयन्तु शांता भगिनी हरि ओम भगिनी हरि ओम रेखाङ्कितानि पदानि आश्रित्य प्रश्ननिर्माणं कुरुत कावेरी कर्णाटकस्य जीवनदी अस्ति कावेरी कस्य जीवनदी अस्ति अगस्त्यः लोभमुद्रां वृणोति अगस्त्यः कां वृणोति कावेरी नद्याः विषये अनेकाः पुराणकथाः सन्ति कस्याः विषये अनेकाः पुण्यकथाः सन्ति पुराणकथाः सन्ति उत्तराणि पश्यन्तु धन्यवादः भगिनी धन्यवादः भगिनी राजमातंगी भगिनी नमस्ते भगिनी नमस्ते नमस्ते महोदय कावेरी तलकावेरी इति स्थाने उद्भवति कावेरी कुतः उद्भवति कावेर्यां स्नानेन सर्वपापानि नश्यन्ति इति जनाः भावयन्ति कावेर्याः कीदृश्याः जनाः भावयन्ति कीदृशीं सॉरी पश्यामः धन्यवादः भगिनी धन्यवादः भगिनी अत्र तलकावेरी इति स्थाने इति अस्ति स्थाने इति सप्तमी विभक्तिः अस्ति अतः सर्वदा सप्तमी विभक्तौ अस्ति चेत् तदानीं प्रश्नः कुत्र इत्येव भवति इदानीं यदि स्थानात् इति अभविष्यत् तर्हि कुतः इति वक्तुं शक्यते स्म अतः स्थाने इति अस्ति इति कारणतः कुत्र उद्भवति कावेर्यां स्नानेन सर्वपापानि नश्यन्ति इति जनाः भावयन्ति अत्र किम् इति जनाः भावयन्ति तावदेव पर्याप्तम् एवमपि शक्यते अत्र प्रथमं जनाः इति स्वीकृत्य जनाः किम् इति भावयन्ति उभयतापि शक्यते अग्रे
हरीन् मेहता महोदय। आं भगिनि। कावेरी शब्दस्य रूपाणि सर्वविभक्तिवचनेषु लिखत। इकारान्तः स्त्रीलिङ्गः कावेरी शब्दः। कावेरी कावेर्योः कावेर्यः। हे कावेरी हे कावेर्यो हे कावेर्यः। कावेरीं कावेर्यो कावेरीः। कावेर्या कावेरीभ्यां कावेरीभ्यः। कावेर्यै कावेरीभ्यां कावेरीभ्यः। कावेर्याः कावेरीभ्यां कावेरीभ्यः। कावेर्याः कावेर्योः कावेरीणां कावेर्यां कावेर्योः कावेरीषु। पुनः प्रथमा विभक्ति में एकवारं पठतु महोदय। आं भगिनि। कावेरी कावेर्योः कावेर्यः। कावेर्यौ कावेर्यौ अस्तु या ट्रू। थैंक यू धन्यवादः। धन्यवादः। गौरी शब्दः यथा भवति तथैव कावेरी शब्दः अपि। गौरी गौर्यौ गौर्यः। कावेरी कावेर्यौ कावेर्यः। गौरी शब्दं जानन्ति इति चिन्तयामि। आम्, कावेर्या कावेरीभ्यां कावेरीभिः। सम्यक्, तद् परिष्कृत्य स्थापयामि। धन्यवादः भगिनी। चन्द्ररेखा भगिनी अग्रे। वेंकट महोदय। नमो नमः। नमो नमः। लोकोद्धारार्थम लोका प्लस उद्धारार्थम लोकोद्धारार्थम गुणसंधि। नेच्छामि ना प्लस इच्छामि नेच्छामि गुणसंधि। प्रावहत् प्रा प्लस आवहत् प्रावहत् इति सवर्ण दीर्घ संधि। महोन्नतः महा प्लस उन्नतः महोन्नतः गुणसंधि। सम्यक् महोदय। तत्र प्र प्लस अवहत् लङ् लकारः अवहत् दीर्घं नास्ति। अस्तु धन्यवादः। धन्यवादः। उत्तराणि अवलोकयन्तु। सन्धिं सर्वेपि अभ्यासं कुर्वन्तः सन्ति इति चिन्तयामि। अग्रे राजु एन् महोदय। राजु एन् महोदय। अस्तु, पुनः अवकाशं ददामि। अद्वैत महोदय। अद्वैत महोदय। मम ध्वनिः श्रूयते खलु सर्वैः? पुनः अवकाशं ददामि। गुरुमूर्ति महोदय। राम राम महोदय। राम राम राम। या अन्यतमः अन्यताम् अन्यतमा स्वतंत्र स्वतंत्र स्वतंत्रता स्वतंत्रताम स्वतंत्रतम भर्ता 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 भार्या पावन पावनी पावनम एषः
एषा एषा एषः एषा छात्रः छात्रा विद्यार्थी विद्यार्थियः विद्यार्थिनी। सम्यक्, धन्यवादः महोदय। धन्यवादः महोदय। अहमत्र स्त्रीलिङ्गं पुनः नपुंसकलिङ्गम् उभयमपि दत्तवती। अन्यतमा, अन्यतमः, अन्यतमा, अन्यतमं, स्वतन्त्रः, स्वतन्त्रा, स्वतन्त्रं, भर्ता, भार्या, पावनः, पावनी, पावनम्, एषः, एषा, एतत्, छात्रः, छात्रा, विद्यार्थी, विद्यार्थिनी। अग्रे अद्वैत महोदय। आं शिक्षिका। आम्। शृणोमि वा? आं श्रूयते, वदतु। आं शिक्षिका। सृजा सृजविसर्गे सृजं विसर्गे तुदादिः परस्मैपदी सकमेकः सकर्मकः सकर्मकः कर्तारि भूतकाले लङ्लकार परस्मैपदरूपाणि असृजन् असृजताम् असृजन् असृजः असृजाताम् असृजताम् असृजत् असृजाम् असृजाव असृजाम। मध्यमपुरुषं पुनः पठतु। असृजः असृजताम् असृजत। सम्यक्, असृजत सम्पूर्णम्। धन्यवादः। धन्यवादः। अग्रे अनुस्मिता भगिनी। राम राम भगिनी, अहं गोपाल। विस्मरति कर्तरि भूतकाले लङ्लकाः परस्मैपदरूपाणि। व्यस्मरत् व्यस्मरतां व्यस्मरन् व्यस्मरः व्यस्मरतं व्यस्मरत व्यस्मरं व्यस्मराव व्यस्मराम। सम्यक् महोदय, धन्यवादः। धन्यवादः। अत्र कदाचित् प्रश्नः भवेत्, व्यस्मरत् इति किमर्थम्? किमर्थम् इत्युक्ते वि इति उपसर्गः अस्ति, स्मृ धातोः रूपाणि स्मरति, स्मरतः, स्मरन्ति इति वर्तमानकाले लट्लकार रूपाणि स्मरति इति। लङ्लकारे अस्मरत् इति भवति। तर्हि अस्मरत् पुनः वि प्लस् अस्मरत् इति भवति चेत् व्यस्मरत् इति भवति। व्यस्मरत्, व्यस्मरतां, व्यस्मरन् इत्येवं रूपाणि भवन्ति। अग्रे श्रीप्रिया भगिनी। नमस्कारः। नमस्कारः। संभवति कर्तरि भूतकाले लङ्लकार परस्मैपद रूपाणि। संभवत्, संभवतां, संभवन्, संभवः, संभवतं, संभवत,
संभवतं संभवं संभवाव संभवाम भगिनी पुनः सम्यक् पश्यतु। संभवत् संभवत् वा समभवत् वा? समभवत् आं भगिनि समभवत् समभवतां समभवन् समभवः समभवतं समभवत समभवतं समभवं समभवाव समभवाम। सम्यक्। तत्र मध्यमपुरुषे समभवः समभवतं महाप्राणः नास्ति, समभवत अत्रापि अल्पप्राणः एव। धन्यवादः भगिनी। धन्यवादः भगिनि। व्यस्मरत् इत्यत्र यथा उक्तम् एवमेव अत्रापि सम् इति उपसर्गः भूधातुः। भूधातोः लट्लकाररूपाणि भवति भवतः भवन्ति। लङ्लकारे कथं भवति? अभवत् इति भवति। तर्हि इदानीम् अभवत् इति रूपं जानीमः। सम् इति उपसर्गः अस्ति। सम् उपसर्गः तथा अभवत् इति अस्ति चेत् कथं भवति? समभवत् इति रूपाणि भवन्ति। अग्रे वृंदा भगिनी। Sure, one निमिष, can you just wait for some time? Yes. अस् भुवि भूतकाले लङ् लकारः परस्मैपदरूपाणि आसीत् आस्ताम् आसन् आसीः आस्तम् आस्त आसम् आस्व आस्म। सम्यक् भगिनी, धन्यवादः। धन्यवादः। श्रीनिवासन महोदय। राम राम राम। गच्छति ग्लं गतौ भवाद्भिः भवादिः परस्मैपदी सकर्मकः कर्तरि भूतकाले लङ् लकार परस्मैपदी रूपाणि अगच्छत अगच्छताम् अगच्छन् अगच्छः अगच्छतम् अगच्छत अगच्छम् अगच्छाव अगच्छाव। धन्यवादः महोदय। अत्र भ्वादिः इति। भ्वादिः। ये अवकाशं न प्राप्तवन्तः हस्तम् उत्तोलयन्तु। प्रियदर्शिनी भगिनी। नमस्ते भगिनी। नमस्ते। प्रवहति प्रापणे भ्वादिः उपयभति द्विकर्मक कर्तरि भूतकाले लङ् लकार परस्मैपद रूपाणि। प्रथमपुरुषक प्रावहत् प्रावहतां प्रावहन्। मध्यमपुरुषक प्रावहः प्रावहतं प्रावहत। उत्तमपुरुषक प्रावहं प्रावहाव प्रावहाम। सम्यक् पठितं भगिनी। अग्रे प्रज्ञा भट्ट भगिनी। नमस्ते। नमस्कारः। प्रविशति प्र प्लस विश प्रवेशने सुदादिः परस्मैपदी सकर्मकः कर्तरि भूतकाले लङ्लकार परस्मैपदरूपाणि प्राविशत् प्राविशतां प्राविशन् प्राविशः प्राविशतं प्राविशत प्राविशं प्राविशाव प्राविशाम। सम्यक् भगिनी, धन्यवादः।
धन्यवादः। अन्ये के सन्ति एतावता अहं न प्राप्तवती इति? अमिता भगिनी, अमिता भगिनी, नमस्ते भगिनी। नमस्ते। अन्यलिङ्गे परिवर्तयत्। बालकाः बालिका, प्रियतरः प्रियतमा, तं तां तत्, सः सा तत्, दुर्लभा दुर्लभः, भीतः इज इट भीति, हाँ भगवान हाँ पर्याप्तम्। भगवान अग्रे अग्रे अनन्तरम् उत्तराणि पश्यन्तु। अग्रे आनंद रामचंद्रन महोदय। आनंद महोदय अस्ति वा? प्रायः नास्ति इति मन्ये। संध्या भगिनी, संध्या भगिनी, प्रियदर्शिनी भगिनी, भगवान भगवती सुधा सुदः नदी नदः नदः एषा एषः एतत् इयम् अयम् अनेके अनेकम् अनेकः। धन्यवादः भगिनी। धन्यवादः। अत्र अहम् अनेके इति अनेकः अनेकौ अनेके अनेके इति पुल्लिङ्गे बहुवचने अपि रूपमस्ति। अनेका अनेके अनेकाः इति स्त्रीलिङ्गे द्विवचने रूपमस्ति। अहमत्र स्त्रीलिङ्गे द्विवचनरूपं स्वीकृतवती प्रश्नरूपेण, अतः अनेकौ इति द्विवचनम्, अनेकम् अनेके अनेकानि इति द्विवचनम्। यदि बहुवचने अनेकः अनेकौ अनेके इति बहुवचने प्रश्नं स्वीकुर्वन्ति चेत् स्त्रीलिङ्गे अनेकाः, नपुंसकलिङ्गे अनेकानि।
तत्र उभयतापि स्थापयित्वा अहम् अप्लोड् करिष्यामि। अग्रे